मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणस्कृताः कुक्षौ च सागराः सर्वे सत्त्वद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो हिदर्वणः अङ्गैश्च सहिताः सर्वे कलिशाम्बु समास्कृताः यमने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेस्मिन् कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी च ख्याता पञ्चगङ्गा प्रकीर्तिताः करशोदकेन देवम् आत्मानं पूजाद्रव्याणि सम्प्रोक्ष्य अपवित्र पवित्रो वा सर्वावस्थाङ्गतो विवा यस्परेत् पुण्डरीकाक्षं सभाख्य अभ्यन्तरसुचिः पुण्डरीकाक्षाय नमः ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्यन्वन्नोतिभिः